अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्रुतम् सपर्यता दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संस्यता सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेत सोभि परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्री भानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुष्वप्न सुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसेरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्य महि ज्योतिर्बिभ्रतं त्वा विचक्षण भास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्य यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो ह्नास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रं ॐ शान्तिश्चान्तिश्चान्तिः अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्रुतम् सपर्यता दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संस्यता सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेत सोभि परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्री भानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुष्वप्न सुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसेरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्य महि ज्योतिर्बिभ्रतं त्वा विचक्षण भास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः
पाजसस्परि वयम् जीवाः प्रतिपस्येम सूर्य यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः सन्नो भवचक्षुषा स्यम्नो हनास्यं भानुना स्यंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ओं शान्तिश्चान्तिश्चान्तिः। अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्रुतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभि परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुष्वप्न सुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसीमहि विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्य महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्य यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः सन्नो भवचक्षुषा स्यम्नो हनास्यं भानुना स्यंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्य सूक्तम् ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्रुतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुष्वप्न सुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं
तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसीमहे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्य महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्य यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना सिंहिमा शम्धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्य येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देव अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसीमहे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्य महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्य यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना सिंहिमा शम्धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते
यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना संहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना संहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः।
अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्भृतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो ह्नास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ओम शांति शांति शांति। अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्भृतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः
पाजसस्परि वयम् जीवाः प्रतिपस्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रं ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देव अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भाम सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रं ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देव अनुमंसरतक्रतुं
तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विशते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीयश्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पाब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विशते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते
यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः।
अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नोह्ना शम्भानुना शंहिमा शम्धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ओम शांति शांति शांति। अध सूर्य सूक्तम् ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देव जायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतो हंवचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः
पाजसस्परि वयम् जीवाः प्रतिपस्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रं ओं शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ओम नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सामा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रम् जीवन्तो जरणामसि महे विश्वाहात्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रं ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदे जति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तम्नो देवा अनुमंसरतक्रतुम्
तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीयश्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पाब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वाभुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हना शम्भानुना शंहिमा शं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः। अध सूर्यसूक्तम्। ॐ नमो मित्रस्य वरुणस्य चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विसते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते
यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः ॐ नमो मित्रस्य वरुणश्च चक्षुषे महोदेवाय सद्धृतं सपर्यत दूरे दृशे देवजायत केतवे दिवस्पुत्राय सूर्याय संशत सा मा सत्योक्तिः परिपातु विश्वतो द्यावाच यत्र ततननानि च विश्वमन्ययन विशते यदेजति विश्वामापो विश्वाहोदेति सूर्यः निते अदेवः प्रदिवो निवासते यदेतसोभिः परितैरधर्यसि प्राचीन्यमन्यदनुवर्तते रज उदन्येन ज्योतिषा यासि सूर्या येन सूर्या ज्योतिषा बाधसे तमो गच्छ विश्वमुदीय श्रीभानुना तेनास्मदिस्वा मुनिरामनाहुते मपामेवामपा दुःस्वप्नसुवा विश्वस्य हि प्रेषितो रक्षसे व्रतमहेलयन्नुच्छरसि स्वधा अनु यदद्यत्वा सूर्पा ब्रवामहे तं नो देवा अनुमंसरतक्रतुं तन्नो द्यावा पृथिवी तन्न आपह इन्द्रः शृण्वन्तु मरुतोऽहं वचः मा सूने भामा सूर्यस्य संदृशि भद्रं जीवन्तो जरणामसि महे विश्वाहा त्वा सुमनसः सुचक्षुषः प्रजावन्तो अनमेव अनागसः उद्यन्त्यं त्वा मित्रमहो दिवे दिवे जोग्जीवाः प्रतिपश्येम सूर्या महिर्ज्योतिर्बिभ्रतं त्वा विचक्षणभास्वन्तं चक्षुषे चक्षुषे मयः आरोहन्तं बृहतः पाजसस्परि वयं जीवाः प्रतिपश्येम सूर्या यस्य ते विश्वा भुवनानि केतुवा प्रचेरते निच विशन्ते अक्तुभिः अनगास्त्वेन हरिकेश सूर्याह्नाह्नानो नस्य सावस्य सोदिः शन्नो भवचक्षुषा शम्नो हनास्यं भानुना शंहिमास्यं धृषेण यथा शमसद्वश्चन्दुषे दूरोषे तत्सूर्यद्रविणं देहि चित्रौ ॐ शान्तिश्चान्तिश्चान्तिः।